कुमारोपनिषत्। अम्भोधिमध्ये रविकोट्यनेकप्रभां ददात्यश्रितजीवमध्ये। ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु। विराजयोगस्य फलेन साक्ष्यं ददाति नमः कुमाराय तस्मै। ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु। येतीतकाले स्वमतात् गृहीत्वा श्रुतिं करोत्यन्यजीवान् स्वकोले। ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु। यस्यांश्च जीवेन सम्प्राप्नुवन्ति द्विभागजीवांश्च समैककाले। ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु। प्रचोदयान्नादः हृदि स्थितेन मन्त्राण्यजीवं प्रकटीकरोति। ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु। बान्धव्यकल्लोलः हृद्वारिदूरे विमानमार्गस्य च यः करोति। ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु। सद्धीक्षया शास्त्रशब्दस्मृतिहृद्वातांश्च चिन्नादनुभूतिरूपम्। ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु। दीक्षा विधिज्ञानचतुर्विधान्यप्रचोदयान्मन्त्र दैवाद्वरस्य। ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु। कोट्यद्भुते सप्तभिरेव मन्त्रैर्दत्त्वा सुखं कश्चित् यस्य पादम्। ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु। स्वस्वाधिकारांश्च विमुक्तदेव शीर्षेण संयोगयेद्यस्य पादम्। ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु। होङ्कारशब्देन सृष्टिप्रभावम् जीवस्य दत्तं स्ववरेण येन। ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु। वीराजपत्रस्तकुमारभूतिं ये भक्तहस्तेन संस्वीकरोति। स सर्वसम्पत्समवाप्तिपूर्णः भवेद्दि संयाति तं दीर्घमायुः। एतादृशानुग्रहभासिताय साकल्यकोलाय वैषण्मुखाय। ॐ हंसः ॐ तस्मै कुमाराय नमो अस्तु। ॐ श्री सुब्रह्मण्याय नमः।